श्रीवारी चानल प्रेक्षक महाशय स्वागतम् स्वामी अष्टोत्तर शतनामावलि ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ज्ञानप्रदाय नमः ॐ सीतादेवीमुद्राप्रदायकाय नमः ॐ अशोकवनिकाक्षेत्रे नमः ॐ सर्वमायविभञ्जनाय नमः ॐ सर्वबन्धविमोक्त्रे नमः ॐ रक्षो सकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशनाय नमः परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिसेननायकाय नमः ॐ भविष्यच्चतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलद्वालसन्नद्धलम्ब मानसिकोज्ज्वलाय नमः गन्धर्वविद्या नमः ॐ महाबलपराक्रमाय नमः ॐ गन्धर्वविद्या नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमोक्त्रे नमः ॐ श्रृङ्खला नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः रामदूताय नमः ॐ प्रजापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ीताशोकनिवारकाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महाद्युतये नमः चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ अक्षहन्त्रे नमः काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किणीभञ्जनाय नमः श्रीमते नमः ॐ प्राणभञ्जनाय नमः ॐ गन्धमाधनशैलस्ताय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः सुरार्चिताय नमः ॐ महातेजसे नमः ॐ महाचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः क्षाय नमः ॐ वार्धिमैनाकपूजिताय नमः ॐ कबलीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ीवसन्धात्रे नमः ॐ महिरावणमर्दनाय ॐ स्फटिकाभाय नमः ॐ स्फटिकाभाय नमः ॐ वागदीशाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः त्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवनगाहत्रे नमः ॐ शुचये नमः ॐ वाग्मिने नमः व्रताय नमः ॐ कालनेमि प्रमधनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ता सन्नात्मने नमः ॐ शतकण्ठमदापहृते नमः ॐ योगिने नमः ॐ रामकधालोलाय नमः ॐ ीतान्वेषणपण्डिताय नमः ॐ वज्रधंष्टाय नमः ॐ वज्रनखाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः इन्द्रजित्प्रहितामोघब्रह्मस्त्रविनिवारकाय नमः ॐ पार्थद्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवाधुरन्तराय ఇది శ్రీ ఆంజనేయ స్వామి అష్టోత్తర శతనామావళి ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి